सद्गुरुनाथ महाराज की जय। आज हमारे समक्ष बहुत बड़े सौभाग्य की बात है कि श्री मुक्तानंद संस्कृत महाविद्यालय में आयोजित गुजरात राज्य संस्कृत बोर्ड से ये शिक्षण कार्यशाला, तो इनमें स्वागत करता हूँ मैं सभी महामहिम उपस्थित विद्याधरों का, जो अलग अलग तरीके से अपने विद्या के क्षेत्र में योगदान दे रहे हैं। और इसकी एक बहुत बड़ी सीढ़ी हैं जो सोपान दर सोपान चलती जाएगी आगे। और तो कुछ मेरी जिज्ञासाएं हैं श्री मुक्तानंद संस्कृत महाविद्यालय की पक्ष से कि संस्कृत भाषा और भी क्या क्या है, एक और ये बताना किस तरह संभव होगा जन सामान्य को कि संस्कृत भाषा और क्या क्या है। जैसे कि हम यहाँ श्री मुक्तानंद संस्कृत महाविद्यालय एक शांति मंदिर के अंतर्गत है संस्था, जिसके संस्थापक महामंडलेश्वर स्वामी नित्यानंद सरस्वती जी महाराज हैं। वो हमें सिखाते हैं कि पद्धति क्या होनी चाहिए। जो हम विद्यालय में सीखते हैं कि देवो भूत्वा देवम यजेत, उसका क्रियान्वित रूप वो हमें बताते हैं कि आप मंदिर में किस तरह बैठेंगे, पूजा पाठ इत्यादि सही तरीके से करेंगे। तो ये चीज़ क्या साधुओं के साथ मिलकर के और अच्छी हो सकती है, या हमारा योगदान इसमें क्या हो सकता है। तो ये और क्या क्या है कि किस तरह हम बता सकते हैं जन सामान्य को। हरिओम। सामान्यतया अस्माकम् एकं सूत्रमस्ति, संस्कृतं सर्वत्र संस्कृतं सर्वेषां। प्राचीनकाले अपि अस्माकं जनभाषा संस्कृतम् आसीत् एव। भाषा आसीत्, अतः अनन्तरं साहित्यम् आगतं। परन्तु साहित्यस्य भाषा व्यवहारस्य भाषा भिन्ना भवति। व्यवहारभाषा सरला भवति, साहित्य की भाषा किञ्चित् प्रौढा भवति। तावदेव भाषायाः भेदः अस्ति। परन्तु सामान्यं यत् स्वरूपं जनभाषायाः पूर्वम् आसीत्, तादृशं सरलमानकसंस्कृतं साहित्येपि तादृशाः बहवः प्रयोगाः सन्ति एव। अतः प्रमाणभूतम् एतत् सर्वमस्ति। पाणिनिद्वारा अपि एतादृशाः प्रयोगाः बहु दर्शिताः अस्ति। तान् सर्वं स्वीकृत्य अस्माभिः भाषायाः सरलस्वरूपम् आनेतव्यम् अस्ति। अस्माभिः परिणामकारी प्रयोगमपि अस्माभिः कृतः अस्ति। 10 दिनानि घण्टाद्वयं यः कोऽपि अबालवृद्धः यः कोऽपि आगत्य उपविश्य संस्कृतसम्भाषणं पठति चेत् 10 दिनाभ्यन्तरे एव सः संस्कृतेन वक्तुं पारयति। अतः सफलप्रयोगः अस्ति। एतेन प्रयोगेण एव समग्रभारते संस्कृतस्य महत् परिवर्तनम् आगतमस्ति। बहवः तादृशाः सन्ति। सामान्यजनाः, अशिक्षितजनाः, इंजीनियर् जनाः, चिकित्सकजनाः, वकीलजनाः, एतादृशाः सर्वे अपि साहित्यकाराः, एते सर्वे अपि इदानीं तादृशाः सन्ति, संस्कृतेन वक्तुं पारयन्ति। यथा एन् गोपालस्वामी, अस्माकं सर्वोच्चन्यायालयस्य न्यायाधीशः महोदय लाहटी महोदयः, एतादृशा संस्कृतभारतीम् आगत्य वर्गम् उपविश्य एते पठितवन्तः, तेपि संस्कृतं वक्तुं पारयन्ति। सफलप्रयोगः अस्ति। एतेन प्रयोगेण एव वयं वर्गखण्डमपि गच्छामः। वर्गखण्डस्य भाषा अपि संस्कृतम् एव भवेत्, पाठनस्य भाषा संस्कृतं भवेत्। एवं भविष्यति चेत् बालकानां मुखे संस्कृतम् आगमिष्यति। बालकानां मुखे आगमिष्यति चेत् आगामी पीढ़ी संस्कृतस्य एव अस्ति, तद् निश्चयेन। धन्यवादः। अतीव सुंदरम उपदेशः अस्माभिः पालनीयः एव भविष्यति इति अहं मन्ये। अन्यः अपि प्रश्नः अस्ति यत् वयं श्रुतवन्तः, प्रयोजनम् अनुद्दिश्य मन्दोपि न प्रवर्तते। कथं ते ग्रामीणाः नागरिकाः ये संस्कृतं न जानन्ति अथवा येषां गृहे संस्कृतस्य वातावरणं नास्ति, ते कथं संस्कृतं जानीयुः, अथवा उनकी आवश्यकता क्या है, उनको संस्कृत की आवश्यकता क्यों पड़े,
ये मतलब ये सवाल हमारे लिए है कि वो पूछेंगे कि हम संस्कृत क्यों पढ़ें या संस्कृत सिर्फ भाषा है, तो उनकी तरफ से ये प्रश्न है कि उनको संस्कृत क्यों पढ़नी चाहिए सामान्यतया। हरिओम। अस्माकं भारतस्य मूलभाषा संस्कृतमस्ति। वस्तुतः भारतस्य नामेव संस्कृतमस्ति। यदा भारतात् संस्कृतं गतं तदा भारतस्य नाम इंडिया इति जातं। वयं सर्वे इंडिया प्लस संस्कृतं बराबर भारतं कर्तुम् इच्छामः। कारणं भारतम् इति नाम अस्ति। भा भा इत्युक्ते प्रकाशः। प्रकाश इत्युक्ते ज्ञानस्य प्रतीकं। तो ज्ञाने रतम् इति भारतम् इत्युक्ते ज्ञानशक्ति अस्माकं भारते अस्ति इति कारणेन भारत समृद्धः आसीत्, गौरवशाली आसीत्। तदा संपूर्ण विश्वस्य मार्गदर्शनं भारत करोति स्म। भारत विश्वगुरुः इति आसीत्। इदानीम् आसीत् इति वयं वदामः, अस्ति इति संशयः अस्ति, किन्तु विश्वः इच्छति भारत पुनः विश्वगुरुः भवेत्। तो कथं किमर्थम् इच्छति? ज्ञानबलेन इच्छति। भवनं विशाल भवनानि सन्ति, मार्गाः सन्ति, यानानि सन्ति, अथवा एतत् सर्वं भौतिकं यद् अस्ति तेन कारणेन वयं विश्वस्य मार्गदर्शनं कर्तुं शक्नुमः इति नास्ति। ज्ञानम् अस्ति चेदेव शक्यते। इदानीं ज्ञानस्य भाषा का? ज्ञानस्य भाषा तो संस्कृतम् अस्ति। अतः सामान्यजीवने यदि संस्कृतम् आगच्छति तर्हि संस्कृतस्य इदानीं महोदयेन यद् पृष्टं कि सामान्यमनुष्यः किमर्थं संस्कृतं पठेत्, ग्रामीणजनः किमर्थं पठेत्, तर्हि एकम् उदाहरणं तु तदेव अस्ति कि वयं सर्वे भारतीयाः, अस्माकं सर्वेषां भिन्ना भिन्ना भाषा अस्ति। अहं यदि गुजरातीं वदामि चेत् अहं गुजरातीयः इति कथ्यते। अहं मराठीम् इति वदामि चेत् मराठीयः इति कथ्यते महाराष्ट्रस्य। यदि कन्नड वदामि तर्हि कर्णाटकस्य। हिन्दीं वदामि चेत् भारतस्य न, केवलम् उत्तरभारतस्य, दिल्ली, उत्तरप्रदेश, राजस्थान अथवा मध्यप्रदेश। हिन्दीं वदामि चेदपि भारतस्य प्रतिनिधि नास्मि। किन्तु यदि संस्कृतेन वदामि चेत् कस्यपि राज्यस्य प्रतिनिधि नास्मि। अहं महाराष्ट्रस्य न, अहं कर्णाटकस्य न, अहं गुजरातस्य न, अहम उत्तरभारतस्य न, अहम दक्षिणभारतस्य न, अहम भारतीयः इति बोधः भवति। अतः यः सामान्यजनः अपि अस्ति, यदा अहं भारतीयः इति बोधः भवति चेत् भारतस्य कृते मया जीवनं करणीयं भवति इति भावः आगच्छति, एषः विचारः आगच्छति, संस्कृतिः आगच्छति। अस्माकं मध्यप्रदेशे एकः लघुग्रामः अस्ति, जिरि इति ग्रामः। तत्र सामान्यतया 70% अनपढ़जनाः सन्ति, किन्तु संस्कृतग्रामः इति प्रसिद्धः सः। तर्हि सः ग्रामः अस्ति, तर्हि किमर्थं संस्कृतग्रामः इति कृतः? संस्कृतग्रामः न आसीत्, तस्मात् पूर्वं सः ग्रामः ग्रामः न आसीत्। तत्र सर्वे मदिरां पिबन्ति स्म, संस्कृतिः न आसीत्। किन्तु यदा संस्कृतस्य पाठनं संस्कृतभारती कार्यकर्तारः तस्मिन् ग्रामे सम्भाषणद्वारा भाषां पाठितवन्तः। इदानीं ग्रामीणाः संस्कृतं वदन्ति, संस्कृतेन सम्भाषणं कुर्वन्ति, तर्हि संस्कारः आगतः। इदानीं गृहे स्वच्छं वातावरणमस्ति, मदिरां न पिबन्ति, व्यवसायानि सन्ति तानि न सन्ति। तत्र गृहे तुलसी अस्ति, भारतीयपरम्पराया गृहाणि निर्मितानि, एक आदर्श हिंदू परिवारः यथा भवति तथा ग्रामस्य वातावरणम् अस्ति। यदा ग्रामं गच्छामः चेत् अस्माकं प्राचीनपरम्परायाः ग्रामः इति भावः भवति। अतः अस्माकं ये दुर्गुणाः सन्ति, अस्माकं ये कुसंस्काराः सन्ति, अस्माकं ये कुविचाराः सन्ति, तेषां सर्वेषां यदि परिष्कारः करणीयः तर्हि संस्कृतम् अत्यन्तम् अनिवार्यं। संस्कृतेन विना न संस्कारः अस्ति, न संस्कृतिः अस्ति, न परंपरा अस्ति, न मनुष्यत्वम् अस्ति। वयं मनुष्यत्वम् इति वदामः खलु। शर्करा अस्ति, शर्करा शक्कर खाण्ड्, यदि मधुरं नास्ति तर्हि शर्करा नास्ति, मधुरम् अस्ति चेदेव शर्करा अस्ति। तथैव लवणत्वम् इति अस्ति,
तत्र लवणस्य यत् तत्त्वं नास्ति चेत् लवणं नास्ति, तथैव मनुष्यत्वं यत् तत्त्वम् अस्ति तदा एव सः मनुष्यः भवति। केवलं शरीरमस्ति, शरीरेण न भवति। मनुष्यत्वं संस्कृतम् आनयति। यदा सः संस्कृतं पठति तदा सः मनुष्यः भवति। और अस्माकं देशस्य कृते, समाजस्य कृते, राष्ट्रस्य कृते मनुष्यः आवश्यकः, शरीराणि न। अतः शरीरं मनुष्यं करोति, मनुष्यत्वम् आगच्छति, तदा एव वयं समाजे परिवर्तनम् आनेतुं शक्नुमः। समाजे परिवर्तनम् आगच्छति तर्हि देशे विश्वे च शान्तिः भवति। सर्वे शान्तिम् इच्छन्ति। सम्भाषणद्वारा विश्वशान्ति, विश्वकल्याणम् एकः एव मार्गः, सम्भाषणतः विश्वकल्याणपर्यन्तं। तदर्थं सर्वेषां भारतीयानां कृते संस्कृतम् आवश्यकम्, अनिवार्यम्। भूरिशः साधुवादः महोदयेभ्यः। परिष्कारेण दुर्गुणान् दूरीकर्तुं संस्कृतस्य नित्यपठनं पाठनम् आवश्यकम् इति तेन उक्तं। यदि वयं सर्वं कुर्मः येन सर्वं शुद्धं भवेत्, परिष्कारेण तेन अवज्ञातम्। अग्रिमा जिज्ञासा अस्ति, युवा पीढ़ी। ये हर इंटरव्यू में होता होगा कि युवा पीढ़ी के लिए क्या, लेकिन संस्कृत से जुड़ने के लिए युवा पीढ़ी को समय लगता है, ये भी है। और ये आज के वातावरण की एक गंध भी है कि समय लगता है, लेकिन जो तकनीकी है उसके माध्यम से चल ही रहा है। और किस हद तक चल सकता है, इसके विषय में हमारा क्या योगदान। जैसे हम संस्कृत के पुत्र भी हैं और पिता भी हैं, पाति इति पिता, हम रक्षक भी हैं उसके और उसको बढ़ाने वाले भी हैं। तो हम पिता होने के नाते संस्कृत संतति को किस तरह हृष्ट पुष्ट कर सकते हैं, उसका पालन पोषण कर सकते हैं। इदानीं कोरोना काले एव प्रसिद्ध हरिद्वारतः अस्ति रूडकी IIT वयं जानीमः। तत्रत्य छात्राः उक्तवन्तः अस्माभिः संस्कृतं पठनीयम्। अनन्तरम् अस्माकं कार्यकर्तारः केचन तान् सर्वान् पाठितवन्तः सम्भाषणपाठनानन्तरं तेषां जिज्ञासा जाता, अरे वयं रूडकी अत्र पठामः, IIT समग्र भारते प्रसिद्धं, वयं किमपि नूतनं कुर्मः। अतः ते सर्वे मिलित्वा चिन्तितवन्तः कोरोनाकाले अस्माभिः एतादृशानि शिबिराणि अस्माकम् अन्यत्र ये जनाः सन्ति सर्वेपि पठेयुः। अतः ते प्रयत्नं कृतवन्तः, आन्लैन् तत्सर्वं स्थापितम्। अनन्तरं मनसि आसीत् कति सहस्रजनाः, 1,100 जनाः कदाचित् तद् सर्वं पूरयिष्यन्ति आवेदनपत्रं, परन्तु 10,000-अधिकं जनाः आवेदनं कृतवन्तः, वयम् इच्छामः संस्कृतं। तर्हि इदानीं कथम् आयोजनं करणीयं, सर्वेषां चिन्ता जाता। परन्तु संस्कृतभारती पृष्ठे आसीत्, भवद्भिः चिन्ता न करणीया, वयं सर्वे स्मः। आवेदनपत्राणाम् अनन्तरम् एतत् कुतः कुतः के सन्ति तत्सर्वं कृतं। गुजरातः कति सन्ति, राजस्थानतः कति सन्ति, कर्णाटकतः कति सन्ति, एवम् आहत्य सर्वं कृतम्। अनन्तरं 50 जनानाम् एकं तत्र ग्रूप् निर्मितम्। अनन्तरं तेषां कृते एकः सम्भाषणशिक्षकः अपि तत्र योजितः। अस्माकम् आश्चर्यं भवति, समग्रभारतात् सामान्यतया सर्वे अपि अर्थात् 8,000, 7,000, 8,000 जनाः प्रतिदिनम् आगत्य संस्कृतसम्भाषणं पठितवन्तः। एते उच्चक्षेत्रे ये सन्ति पठन्ति ते। अस्तु, एकम् अन्यम् उदाहरणं वदामि वा? अस्तु, मम भाषणं न जातमत इदानीम्। अस्तु, कोटा पूर्णकरणी अस्ति। बेङ्गलूरे एक अभियन्ता जीन्स् धरति,
टी शर्ट धरति तादृशं ते अपि संस्कृतभारत्या कार्यकर्ता कोऽपि तस्य सम्पर्के आसीत् तस्यापि इच्छा आसीत् अहं संस्कृतं पठामि सः कार्यालयं गत्वा तत्र शिबिरं प्रचलति स्म तत्र गत्वा सः पठितवान् अनन्तरं संस्कृतेन सर्वं भाषणादि सम्भाषणस्य आरम्भः कृतः पुनः दृढीकरणाय अपि सः गच्छति स्म दृढीकरणमपि जातं प्रतिसप्ताहं गत्वा अनन्तरं कार्यालयतः सः गच्छति स्म कार्यानेन मार्गे पञ्चर् अभवत् अनन्तरं सः तद् चक्रं सर्वं निष्कासनीयम् एतत् सर्वं करणीयमासीत् सः करोति स्म तदा अन्य एकः आगतः धोती कुर्ता आसीत् त्रिपुण्डः आसीत् शिखा आसीत् एतादृशः कोऽपि पण्डितः सः पण्डितः पश्यति एतस्य यानस्य किमपि अहं किञ्चित् सहायतां करोमि आगच्छति स्म समीपं तदा सः युवकः उक्तवान् अरे भो महाशय भवान् मम सहायताम् आगच्छति संस्कृतेन सः उक्तवान् पण्डितस्य नेत्रे विस्फार्य अरे एषः संस्कृतेन वदति जीन्स् पेण्ट् इत्यादि एतत् सर्वं कथं तत्तु महत् आश्चर्यं जातम् अनन्तरं सः सहायतां करोति मध्ये मध्ये वार्तालापः सर्वं प्रचलति द्वयोर्मध्ये तदा केचन गमनागमनं कुर्वन्ति ते अपि शृण्वन्ति केचन आगताः अपि अनन्तरम् उक्तवन्तः अरे भवन्तः तावत् कार्यं समापितं भवन्तः सर्वे भवन्तौ द्वौ संस्कृतेन वदतः वा आं वयं संस्कृतेन आवां वदामः अस्तु परन्तु एकः जनः उक्तवान् महोदय यत् जीन्स् पेण्ट् धारी तं पृच्छति वदति अरे महोदय भवान् यद् वदति तद् अहं ज्ञातुं शक्तवान् भवतः भाषा किञ्चित् तादृशी आसीत् मम अवगमनं जातं बुद्धौ जातं परन्तु महोदय महाशय भवतः भवान् यद् वदति तद् किञ्चित् मम न जातं किमपि अवगमनं न जातं किमर्थम् एषा अस्ति पण्डितस्य भाषा प्रौढा आसीत् कठिना आसीत् एतस्य सरला भाषा अस्माभिः आनेतव्या अस्ति एतादृशाः युवकाः अपि इदानीं बहवः संस्कृतं पठन्ति केवलं पठन्ति न परन्तु तादृशाः अपि इदानीं समर्पिताः अपि आगताः सन्ति कार्यकर्तारः 2 लक्ष यावत् यस्य वेतनं भवति प्रतिमासस्य तादृशाः सर्वं त्यक्त्वा पूर्णकालिककार्यकर्तारः इदानीं बहवः तादृशाः सन्ति अस्माकं भारते संस्कृताय जीवनं समर्पितं कृतमस्ति अत्रापि बहवः तादृशाः अस्माकं छात्राः पठन्ति मम तु निवेदनम् प्रार्थना अस्ति इतः अपि पठनानन्तरम् 1 वर्षं वा वर्षद्वयम् अस्माकं जीवनं पूर्वं समग्रतया संस्कृताय भवतु अरे वनवासी क्षेत्रे गिरिवासी क्षेत्रे एते अस्माकं प्रतीक्षारताः सन्ति ते इच्छन्ति वयमपि संस्कृतम् इच्छामः परन्तु तत्र गत्वा के पाठयिष्यन्ति अतः अस्माभिः सिद्धः भवितव्यम् एवमेव वयं परिवर्तनम् आनेतुं शक्नुमः धन्यवादः बहुत बहुत आभार गुरुजी का सभी महानुभावों का बहुत बहुत आभार उन्होंने हमें समझाया कि संस्कृत के माध्यम से संस्कृति परंपरा कैसे बचाई जा सकती है और उसमें समर्पण ही सबसे बड़ी वस्तु है जो कारगर साबित हो सकती है। तो आप सभी आए, आपका पुनः पुनः स्वागत, बहुत बहुत आभार श्री मुक्तानंद संस्कृत महाविद्यालय की ओर से और शांति मंदिर की ओर से, शांति मंदिर परिवार की ओर से आप सभी का पुनः पुनः स्वागत है। आपके लिए निमंत्रण, आमंत्रण, प्रीति सब अर्पण करता हुआ मैं इस श्रृंखला को यहीं विराम देता हूँ। सद्गुरुनाथ महाराज की जय। जय तु संस्कृतम, जय तु भारतम।